तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं। तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तौ जननि महतीं तां च समयां। यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति।